हरि ओम। हाँ, हरि ओम, सुप्रभात महोदय। हाँ महोदय, सुप्रभातं। हाँ जी। कथमस्ति? हाँ, समीचीनमस्मि। अद्य शिक्षकदिनं वर्तते। सेप्टेम्बर् मासस्य 5 दिनाङ्कः अस्ति। आमाम्। हाँ, भवतः तु मम सर्वश्रेष्ठः आद्यः गुरुवर्यः वर्तते। आम्। भवतः स्थानं मम मनसि, मम हृदये आजीवनपर्यन्तं भविष्यति। अतः आम्। शुभेच्छां दातुं भवन्तम् अहं दूरध्वनिं कृतवान् महोदय। कथमस्ति स्वास्थ्यं भवतः? मम स्वास्थ्यं सम्यक् अस्ति। भवतः? मम अपि बहु उचितं वर्तते भोः। एवं वा? हा, प्रवासं प्रचलति भवतः? आमाम्, अहं रात्रौ आनन्द्यमासम्। हा। अधुना प्रातः प्रस्थानं कृतवान् श्रीरामपुरं प्रति। श्रीरामपुरं प्रति गच्छति। हाँ जी, हाँ जी। हाँ। चलति बहु। भवतः आगमनं कदा भविष्यति लातूरं? भवतः प्रत्यक्षदर्शनं स्वीकर्तुम् इच्छामि। अहं लातूरम् गमिष्यामि 11 दिनाङ्के। हाँ जी, हाँ जी। महोदयः, अद्य तु शिक्षकदिनं वर्तते। भवान् तु गुरुः वर्तते। हा, मम भार्या स्वप्ना, सा अपि मम महागुरुः वर्तते। भवतः अहं संस्कृतज्ञानं स्वीकृतवान्, परन्तु सम्भाषणं कथं करणीयं, वेशभूषा केशभूषा कथं करणीयम् एतस्य मार्गदर्शनं मम भार्या दत्तवती मह्यम्। अतः सा अपि मम गुरुवर्या एव भवति। आमामाम्। हा जी। अस्तु, अन्यत् सर्वं कुशलम्? आं, सर्वं कुशलम्। अहम् 11 दिनाङ्के लातूरम् आगमिष्यामि। वा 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 वा, भवतः स्वागतं मनसा करोमि। कदापि आगच्छतु। भवतः छात्रेण अत्र बहु दीर्घः प्रकोष्ठः, विशालः प्रकोष्ठः निर्माणं कृतवान्। एवं वा? हा, भवतः आशीर्वादेन एव मम समीपे किमपि नासीत् पूर्वं, परन्तु भवतः मार्गदर्शनेन बहु सन्तुष्टः अस्मि महोदय। प्रतिदिनं भवतः नामस्मरणं कृत्वा एव अहं मम विशेषवर्गस्य प्रारम्भं करोमि। मम दिनस्य प्रारम्भः अपि भवति भो। ओहो, एतत् भवान् गुरोः तथा च महागुरोः अपि। रामकृष्ण हरि। हाँ जी। मम उपरि अस्माकं महागुरुः किञ्चित् क्रुद्धः भवति। अरे। अस्तु। हा, तर्हि आगच्छतु महोदय, स्वागतं भवतः। आम् महोदय। हाँ जी, स्वास्थ्यं रक्षतु। आमां, रक्षामि। हाँ जी, धन्यवादः तर्हि। नमो नमः। हाँ जी महोदय, अधुना अस्माकम् एतत् सम्भाषणम् अभवत्, तत् अहं वाट्सप् उपरि, फेस्बुक् उपरि प्रेषयिष्यामि वा? किं महोदय, किम्? अस्माकम् अधुना यत् सम्भाषणम् अभवत्, तत् रेकार्डिङ्ग् वाट्सप् उपरि, फेस्बुक् उपरि प्रेषयिष्यामि वा? प्रेषयतु। भवतः किमपि चिन्ता नास्ति? न, किमपि नास्ति। अस्तु, धन्यवादः तर्हि महोदय। नमो नमः। हाँ जी। नमो।